ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्तिगिरां गुरुं टीकां सुषुहितां कुरुवे तर्कसङ्ग्रहदीपिकां वन्दे गुरुं शुभं साम्बं दक्षिणामूर्तिमव्ययं यद्वन्दनेन मन्दोऽपि विन्देद् गुरुसमानताम्। अनुमानं विभजते अनुमानं द्विविधमिति स्वार्थं परार्थं चेति स्वार्थं स्वानुमिति हेतुः। यत्र हि स्वयमेव किं धूमादग्निमनुमा किं यत्र यत्र धूमस्तत्राग्निरिति महानसादौ धूमवह्नोः व्याप्तिं गृहीत्वा पर्वतसमीपं गतः सद्यते च वह्नौ इत्यादिकं तत्र भवति। तर्हि तत्र भूयो दर्शनेन तत्र व्याप्तिं गृहीत्वा इति उक्तं। नाम वह्निधूमयोः भूयो दर्शनेन व्याप्तिं गृहीत्वा तत्र पर्वतसमीपं गतस्तद्गते च धूमं तद्गते च पर्वते वह्निं सन्दिहानः पर्वते धूमं पश्यन् व्याप्तिं स्मरति यत्र यत्र यति इत्यादिकं तत्र आगच्छति। तर्हि तत्र किमुक्तं व्याप्तिज्ञानं प्रति भूयो दर्शनं कारणं। भूयो दर्शनेन व्याप्तिः गृह्यते इति। नाम यत्र यत्र धूमस्तत्र वह्निः यथा महानसः महानसे चत्वरे अन्यत्र प्रदेशेषु बहुत्र धूमवह्न्योः साहचर्यज्ञानेन तस्य दयोः व्याप्तिग्रहः भवति इति उक्तम्। तर्हि इदानीम् अत्र आशंका भवति पार्थिवत्वं लोहलेख्यत्वम् इति। यत्र यत्र पार्थिवत्वं तत्र तत्र लोहलेख्यत्वं। लोहलेख्यत्वं नाम किं? लोह किं पदार्थं स्वीकृत्य यदि अस्माभिः भूमौ विलिख्यते चेत् तत्र रेखाः भवन्ति खलु, तदेव लोहलेख्यत्वं नाम। तर्हि यत्र पार्थिवत्वम् अस्ति तत्र लोहलेख्यत्वम् इति बहुत्र स्थलेषु इदम् उपपद्यते। बहुत्र स्थलेषु पार्थिवपदार्थेषु लोहलेख्यत्वम् इति उपपादयितुं शक्यते। तर्हि एकेन पुरुषेण यत्र यत्र पार्थिवत्वं तत्र तत्र लोहलेख्यत्वं तत्र बहुषु पार्थिवपदार्थेषु दृष्टम्। किन्तु तावता पार्थिवत्वलोहलेख्यत्वयोः मध्ये तत्र व्याप्तिः सम्भवति वा इत्युक्तौ न सम्भवति। कुतः इत्युक्तौ वज्रमणिरस्ति। वज्रमणिरपि पार्थिव एव, तर्हि तत्र पार्थिवत्वमस्ति, किन्तु मणौ लोहलेख्यत्वं नास्ति। वज्रे छेदनार्थं वा तत्र लेखनार्थं वा पुनः वज्रस्यैव अपेक्षा भवति। तत्र अन्येन केनापि तत्र किं रन्ध्रादिकं वा अथवा लोहलेख्यत्वं तत्र नैव सम्भवति इति अभिप्रायः। तर्हि भूयो दर्शनेन व्याप्तिं गृहीत्वा इत्युक्तं, तर्हि भूयो दर्शनं तत्र न कारणं खलु। भूयो दर्शने सत्यपि व्यभिचारः ज्ञायते। तर्हि कथं वा मूले भूयो दर्शनेन व्याप्तिं गृहीत्वा इति भूयो दर्शनस्य व्याप्तिग्राहकत्वं व्याप्तिग्रहजनकत्वं कथं वा उपपादयितुं शक्यते इति आशंका। तदेव उच्यते ननु पार्थिवत्वलोहलेख्यत्वादौ शतशः सहचारदर्शनेऽपि। शतशः नाम बहुषु शतशः पार्थिवपदार्थेषु लोहलेख्यत्वं दृश्यते। तत्र च पार्थिवत्वमस्ति इति। यद्यपि पार्थिवत्वलोहलेख्यत्वयोः शतशः सहचारदर्शनं नाम सहचारज्ञानम् अस्ति, तथापि सहचारदर्शनेऽपि वज्रमणौ व्यभिचारोपलब्धेः। वज्रमणौ तु व्यभिचारः अस्ति, तत्र पार्थिवत्वसत्त्वेऽपि लोहलेख्यत्वं नास्ति इत्यतः तत्र व्यभिचारः उपलभ्यते। व्यभिचारोपलब्धिर्नाम इदानीं पार्थिवत्वे लोहलेख्यत्वाभावावद् वृत्तित्वं ज्ञातम्। लोहलेख्यत्वं तत्र वज्रमणौ नास्ति, तर्हि लोहलेख्यत्वाभावाधिकरणं वज्रमणिः तत्र पार्थिवत्वम् अस्ति। तर्हि लोहलेख्यत्वाभावद् वृत्तित्वरूप व्यभिचारदसत्वात् भूयो दर्शनेन कथं वा व्याप्तिग्रहः इति चेत् इति आशंका। भूयो दर्शनेन कथं वा व्याप्तिग्रहः भवति इति चेत् तत्र वस्तुगत्या भूयो दर्शनेन इत्यत्र भूयो दर्शनम् उपलक्षणतया उक्तं। तत्र भूयो दर्शनं कारणमिति न अभिप्रायः। यतः भूयो दर्शनं नाम अस्य व्युत्पत्तिः कथं नाम भूयसां दर्शनानां समाहारः इति वा, भूयसां साध्यहेतूनां दर्शनमिति वा, भूयस्सु अधिकरणेषु साध्यहेतूनां दर्शनमिति वा इति विकल्प्य अग्रे व्याख्याने खण्ड्यते। इदं त्रयमपि न सम्भवति। अतः भूयो दर्शनमित्युपलक्षणं तत्र
क्वचित् प्रदेश विशेषेषु वक्तुं शक्यते भूयो दर्शनेन व्याप्तिग्रहणं सम्भवति इति, किन्तु तदेव तत्र कारणमिति न अभिप्रायः। तर्हि तेन किम् अभिप्रेतम् इति चेत् विवक्षितं किम् इत्युक्तौ तदेव उच्यते व्यभिचारज्ञानविरह सहकृत सहचारज्ञानस्य व्याप्तिग्राहकत्वात्। व्यभिचारज्ञानविरह सहकृतं यत् सहचारज्ञानं तदेव तत्र व्याप्तिग्राहकं भवति। सर्वत्र भूयो दर्शनेनापि इदमेव अभिप्रेतं। यत्र व्यभिचारज्ञानं नास्ति, व्यभिचारज्ञानविरहेण सह सहचारज्ञानं कयोः साध्यहेतोः सहचारज्ञानम् अपेक्षते, तदानीमेव तत्सहचारज्ञानमेव साध्यहेतोः सहचारज्ञानमेव व्याप्तिग्रहं प्रति कारणं भवति। तर्हि पूर्वोक्तस्थले किं जातं, पार्थिवत्वलोहलेख्यत्वस्थले यद्यपि तयोः साध्यहेतोः साध्यत्वहेतुत्वेन अभिमतयोः अथवा तयोः सहचारज्ञानमस्ति, तथापि तत्स सहचारज्ञानं व्यभिचारज्ञानविरहसहकृतं नास्ति। वज्रमण्यादौ व्यभिचारज्ञानमस्ति इत्यतः व्यभिचारज्ञानविरहसहकृत सहचारज्ञानरूपकारणस्य अभावात् तत्र पार्थिवत्वलोहलेख्यत्वयोर्मध्ये व्याप्तिग्रहः न भवति इति अभिप्रायः। तत्र तर्हि व्यभिचारज्ञानविरहसहकृतम् इत्युक्तं। तर्हि व्यभिचारज्ञानम् इत्यनेन किम् अभिप्रेतम् इति चेत् व्यभिचारनिश्चयः अथवा व्यभिचारसंशयः। अतः एव संशयनिश्चयसाधारणज्ञानशब्दस्य प्रयोगः कृतः। तदेव उच्यते व्यभिचारज्ञानविरहसहकृत सहचारज्ञानस्य व्याप्तिग्राहकत्वात्। व्यभिचारज्ञानं निश्चयः शङ्का च। व्यभिचारसंशयः अस्ति चेदपि सहचारज्ञानेन व्याप्तिग्रहो न भवति। व्यभिचारनिश्चयः अस्ति चेत् सुतरां व्याप्तिग्रहः न भवति। तर्हि व्यभिचारसंशयः वा व्यभिचारनिश्चयो वा व्याप्तिज्ञानं प्रति प्रतिबन्धकमिति ज्ञातम्। एतादृशव्यभिचारज्ञानं नास्ति इति कथं, नाम केन प्रमाणेन व्यभिचारज्ञानस्य अभावस्य निश्चयः, व्यभिचारज्ञान अभावस्य निश्चयः अपेक्षते वा न वा, अत्र व्यभिचारज्ञानं नास्ति इति। तर्हि कथं वा तत् उपपादयितुं शक्यते, कथं व्यभिचारज्ञानविरहः सम्भवति, तत्र किं प्रमाणम् इति चेत् उच्यते तत्र तद्विरहः नाम व्यभिचारज्ञानविरहः क्वचित् तर्कात् क्वचित् स्वतः सिद्ध एव। तर्कात् व्यभिचारज्ञानस्य अभावः निश्चीयते अथवा क्वचित् स्वतः एव ज्ञायते। यथा इदानीं वह्निधूमस्थले यत्र यत्र धूमस्तत्राग्निरित्युक्तं, तदनन्तरम् अप्रयोजकशङ्का क्रियते खलु, नाम हेतुरस्तु साध्यं मास्तु इत्यप्रयोजकशङ्का क्रियते। तस्य वारणं केन क्रियते, पुनः वह्निधूमयोः कार्यकारणभावेन तस्य वारणं क्रियते। यद्यत्र वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात्। किमर्थं, वह्निः धूमं प्रति कारणम् इत्यतः कारणमस्ति चेत् कार्यम् अवश्यं, नाम कार्यं तु दृश्यते, कार्यमस्ति चेत् अवश्यं तत्र कारणमस्ति इति वक्तव्यं। कारणमस्ति चेत् अवश्यं कार्यं भवति इति न सम्भवति, किन्तु कार्यं तु दृश्यते धूमः, तत्प्रति कारणं तु भवति वह्निः। अतः वह्निर्नास्ति चेत् तर्हि धूमोऽपि न स्यात् इति वह्निधूमयोः यः कार्यकारणभावः स एव अनुकूलस्तर्कः। तर्हि किं क्रियते, तत्र तर्केण एव यद्यत्र वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात् इति तर्केण वह्निधूमयोर्मध्ये व्यभिचारज्ञानस्य विरहः निश्चीयते। इदानीं धूमवान् वह्निरित्यत्र पश्यतु, तत्र धूमः अस्तु मास्तु वह्निरस्तु इति उच्यते चेत् तत्र तादृश अप्रयोजकशङ्का विघटकः तर्कः किमपि नास्ति। किमर्थं, धूमाभावेपि अयोगोळके वह्नेः सत्त्वात्, सप्तायोगोळके। अतः तत्र किमस्ति, तत्र तयोर्मध्ये व्यभिचारज्ञानस्य विरहः अत एव नास्ति। प्रकृतस्थलेपि पूर्वोक्तस्थलेपि व्यभिचारः अस्ति, निश्चीयते वज्रमणौ पार्थिवत्वलोहलेख्यत्वयोर्मध्ये। तदेव उच्यते तद्विरहः क्वचित् तर्कात् क्वचित् स्वतः सिद्ध एव। धूमाग्न्योः व्याप्तिग्रहे कार्यकारणभावभङ्गप्रसङ्गलक्षणः तर्कः। कार्यकारणभावभङ्गप्रसङ्गः स्यात्, भङ्गः स्यात्, कार्यकारणभङ्गः स्यात्, स एव तादृशभङ्गस्य प्रसङ्गः एव तत्र तर्कः। तयोः वह्निधूमयोर्मध्ये यः कार्यकारणभावः, धूमः कार्यं भवति, वह्निः कारणं भवति, तयोर्मध्ये यः कार्यकारणभावः तस्य भङ्गप्रसङ्गः स्यात्, तदेव तत्र तर्कः। भङ्गप्रसङ्गलक्षणः तर्कः किं साधयति, व्यभिचारज्ञानविरहं साधयति, व्यभिचारशङ्कानिवर्तकः व्यभिचारज्ञानविरहं साधयति। अतः व्यभिचारज्ञानविरह सहकृतं तत्र सहचारज्ञानमस्ति, भूयोदर्शनेन सहचारज्ञानमस्ति इत्यतः तत्र तेन तस्मात् वह्निधूमयोर्मध्ये व्याप्तिग्रहः, व्याप्तिः निश्चीयते इति वक्तुं शक्यते। तर्हि समाप्तम्।
तर्हि पुनराशंका भवति इदानीं वह्निधूमयोर्मध्ये व्याप्तिः इत्युक्तौ सकलधूमाः सकलवह्निव्याप्याः इत्यभिप्रायः। सकलधूमाः सकलवह्निव्याप्याः इति कथं वा तत्र ज्ञानमेव कथं वा सम्भवति, यतः सकलधूमानां सकलवह्नीनां च इन्द्रियसन्निकर्ष अभावात्। यतः विप्रकृष्टाः भवन्ति केचन वह्निधूमाः, केचन च भवन्ति अतीत अनागताश्च, सन्निकृष्टाः केचन एव भवन्ति इति स्थितिरस्ति। सकल इति शब्दप्रयोगेण विप्रकृष्टानाम् अतीत अनागतानाम् अपि वह्निधूमानाम् इत्यभिप्रायः आगच्छति। तर्हि कथं वा सकल वह्निधूमयोर्मध्ये व्याप्तिग्रहः सम्भवति इति चेत् ननु सकल वह्निधूमयोः असन्निकर्षात् कथं व्याप्तिग्रहः इति चेत् तथा नास्ति। पूर्वं अन्ते प्रत्यक्षखण्डस्य अन्ते अस्माभिः पठितं यत् सामान्यलक्षणाप्रत्यासक्तिः इति किञ्चित् अपि अस्ति। तदेव उच्यते अत्र वह्नित्वधूमत्वरूप सामान्यप्रत्यासत्या सकलवह्निधूमज्ञानसम्भवात्। अतः सकलवह्निधूमज्ञानं कथं सम्भवति? सामान्यलक्षणाप्रत्यासत्या अलौकिकप्रत्यक्षेण सम्भवति, अलौकिकप्रत्यक्षं सम्भवति। तर्हि इन्द्रियसम्बद्धविशेषक ज्ञानप्रकारीभूत सामान्यविषयकं ज्ञानं तत्र प्रत्यासक्तिः। इन्द्रियसम्बद्धः भवति धूमः, तद्विशेषकं यज्ञानं धूमः इति ज्ञानं, धूमविशेषक धूमत्वप्रकारकं ज्ञानं, तादृशज्ञानप्रकारीभूतं सामान्यं भवति धूमत्वं, तद्विषयकज्ञानमेव प्रत्यासक्तिः। तेन धूमत्वाश्रया सकल धूम विषयकम अलौकिक प्रत्यक्षम सामान्यलक्षणा प्रत्यासत्त्यजन्यं ज्ञानं संभवति। अतः सकल वह्निधूम ज्ञानम अलौकिक प्रत्यासत्या संभवति इत्यतः तत्र सकल वह्निधूमयोर्मध्ये व्याप्तिर्गृह्यते इति वक्तुं शक्यते इति उच्यते। सकल वह्निधूम ज्ञान संभवात् तस्मात् लिंगपरामर्शात् तस्मात् पर्वतो वह्निमान् इति ज्ञानम् उत्पद्यते इति तत्र समाप्तम्। इदानीम् अत्र व्याख्यानं पठामः। अद्य सर्वांशे सम्भवतवान् वा इति पश्यामः। इदानीं स्वार्थानुमानम् इत्युक्तं स्वार्थानुमानं स्वानुमिति हेतुः, स्वानुमिति हेतुः। तर्हि तत्र स्वार्थानुमानम् इत्यस्य व्युत्पत्तिरुच्यते। स्वस्य अर्थः प्रयोजनं, स्वस्य अर्थः येन सिद्ध्यति तद्भवति स्वार्थं, स्वार्थानुमानम्। तर्हि अर्थः तत्र किम्? अर्थशब्दस्य प्रयोजनम् इत्यर्थः। प्रयोजनं कीदृशं प्रयोजनं? साध्य संशय निवृत्तिरूपं प्रयोजनं यस्मात् भवति, नाम स्वस्य अर्थः यस्मात् भवति तत् भवति स्वार्थम् अनुमानं, स्वार्थम् अनुमानं। स्वस्य अर्थः साध्य संशय निवृत्तिः। एवं खलु सामान्यतया वस्तुतः साध्य निश्चयः इति वा वक्तुं शक्यते, साध्य संशय निवृत्तिरिति वा वक्तुं शक्यते। यतः नवीनानां मते साध्य निश्चय सत्वे पुनः सिषाधैषजा प्रयोग अनुमाने प्रवृत्तिरित्युच्यते चेत् तर्हि तत्र संशय निवृत्तिः पूर्वमेव अस्ति। संशयः नास्ति इत्यतः संशय निवृत्तिरूप प्रयोजनं नास्ति चेदपि पुनः इच्छया तत्र पुनरनुमतिर्जायते। तर्हि साध्य निश्चयः एव तत्र प्रयोजनमिति तत्र वक्तव्यम्। अन्यथा तो साध्य संशय निवृत्तिरेव। वह्निरस्ति वा न वा इति साध्य संशये सति प्रायः अनुमाने प्रवृत्तिर्भवति। तर्हि तादृश संशयस्य निवृत्तिरेव भवति येन तद्भवति स्वस्यैव तादृश संशयः अस्ति, अन्यस्य नास्ति। परार्थानुमानम् इत्यत्र चेत् तर्हि इदानीमेव किञ्चित् चेत् परस्य संशयः अस्ति, परस्य संशय निवृत्त्यर्थं यत्र अनुमानप्रयोगः क्रियते तत्र परार्थानुमानं भवति। नाम स्वस्य संशयः नास्ति किन्तु परस्य संशयः अस्ति, साध्य संशयः, तस्य निवृत्त्यर्थं तत्र यत्नः क्रियते। यस्मात् भवति तादृश निवृत्तिः नाम संशय निवृत्तिः, तच्च अनुमानं तदनुमानं भवति परार्थानुमानम् इति वक्तुं शक्यते। स्वस्य अर्थः प्रयोजनं साध्य संशय निवृत्तिरूपं यस्मादिति व्युत्पत्त्या स्वीय संशय निवृत्ति प्रयोजनकाम् अनुमानम् इत्यर्थः, प्रयोजनक अनुमानम् इत्यर्थः जातः। मूले पश्यन्निति नाम पर्वते धूमं पश्यन् व्याप्तिं स्मरति इत्युक्तं खलु। तत्र धूमदर्शनस्य व्याप्तिस्मरणस्य च, धूमदर्शनस्य नाम धूमप्रत्यक्षस्य व्याप्तिस्मरणस्य च एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकम् इति तत्र नियमः। तत्र नियमेन तत्र न्यायेन वा अथवा तत्र व्याप्तिस्मरणं भवति इत्यर्थः। तदेव उच्यते एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकमिति रीत्या दर्शनस्य स्मृतिहेतुत्वादित्यर्थः। नाम किं? सम्बन्धः, व्याप्तिः नाम सम्बन्धः कयोर्मध्ये?
हेतुसाध्ययोर्मध्ये सम्बन्धः। इदानीम् एकः सम्बन्धी तादृशव्याप्त्यात्मक सम्बन्धविशिष्टस्य दर्शनेन अपरः यः सम्बन्धी अस्ति तस्य स्मरणं भवति इत्याशयः। तर्हि एकसम्बन्धी किं धूमः व्याप्तौ एकः सम्बन्धी अस्ति, व्याप्त्यात्मकसम्बन्धविशिष्टः अस्ति, तद्दर्शनेन किं भवति, अपरसम्बन्धिनः वह्नेः स्मरणं भवति, तदपि व्याप्तिविशिष्टतया वह्नेः स्मरणं भवति इत्यर्थः। कथं व्याप्तिग्रहः इति व्यभिचारज्ञानदशायां तदेव उच्यते। कथं व्याप्तिग्रहः नाम इदानीम् अत्र वज्रमणौ व्यभिचारोपलब्धेः इति उक्तं खलु। व्याप्तिग्रहः कथं नाम व्यभिचारज्ञानदशायां न कश्चिदपि व्याप्तिनिश्चयम् अभ्युपैति। व्यभिचार दर्शनस्य व्यभिचारज्ञानदशायाम् इदानीं वज्रमणौ व्यभिचारः दृष्टः, तत्र लोहलेख्यत्वं नास्ति पार्थिवत्वमस्ति इति व्यभिचारः दृष्टः। तदवस्थायां तावत् व्यभिचारज्ञाने सति तु तयोर्मध्ये व्याप्तेः तु व्याप्तिं तु न कोऽपि अङ्गीकरोति, व्याप्तिनिश्चयं तु न कोऽपि अङ्गीकरोति इति वदति। अभ्युपैति इति भूयो दर्शनस्य व्याप्तिनिश्चयहेतुत्वं न सम्भवति इति भावः। वस्तुगत्या अत्र इदम् उपलक्षणं नाम एकः एव दोषः एकत्र प्रदर्शितः। वस्तुगत्या भूयो दर्शन शब्देनैव शब्दे एव कश्चन क्लेशः अस्ति। कथं वा तत्र भूयो दर्शनं हेतुर्भवति इति। तर्हि तत्र विकल्प्य त्रेधा विकल्प्य दूष्यते। इदम् उपलक्षणं भूयो दर्शनमित्यस्य भूयसां दर्शनानां समाहारः इति, भूयसां साध्यहेतूनां दर्शनमिति, भूयस्सु अधिकरणेषु दर्शनम् इति वा अर्थः। नाम त्रेधा भूयस्त्वम् इदानीं कुत्र कुत्र अस्ति, भूयो दर्शनं, दर्शनं कयोः, साध्यहेतोः। तर्हि इदानीं भूयस्त्वं दर्शने उच्यते वा, भूयस्त्वं साध्यहेतोः उच्यते वा, भूयस्त्वम् अधिकरणे नाम साध्यहेतोः यत् एकं समानम् अधिकरणमस्ति तत्र वा उच्यते वा। तर्हि कथमर्थः भवति, भूयसां दर्शनानां समाहारः, भूयसां साध्यहेतूनां दर्शनं, भूयस्सु अधिकरणेषु साध्यहेतूनां दर्शनं। तर्हि भूयस्त्वं दर्शने साध्यहेत्वोः साध्यहेत्वधिकरणे त्रेधा अपि तत्र सम्भवति। तर्हि कुत्र भूयस्त्वम् अभिप्रेतं, त्रयमपि नैव सम्भवति, नाम पक्षत्रयमपि नैव सम्भवति इति उच्यते। कथं नाद्यः भूयसां दर्शनानां समाहारः इति यद्यर्थः स्वीक्रियते, नाम किं ज्ञानस्य भूयस्त्वं नाम नानाज्ञानत्वं ज्ञानम् अभिप्रेतम् इति अभिप्रायः। साध्यहेतोः एव यत् सहचारज्ञानमस्ति तेषां ज्ञानानां भूयस्त्वम् इति यद्युच्यते, नाम बहूनि ज्ञानानि सन्ति चेत्, साध्यहेतोः बहूनि ज्ञानानि सन्ति चेत् तर्हि तयोर्मध्ये व्याप्तिग्रहः भवति इति यद्यर्थः उच्यते। तर्हि किं भवति, एकत्रैव नाम एकस्मिन्नेव अधिकरणे नाम महानसे एव बहुवारं दर्शनं जातं धूमहेतोः चेत् किं भवति, तर्हि तेन किं व्याप्तिनिश्चयः भवति इति वक्तुं शक्यते वा, न सम्भवति। बहुत्र अधिकरणेषु खलु अपेक्षते, अन्यथा व्यभिचारस्य संशयः नैव निवर्तते। पूर्वोक्तस्थलेपि पार्थिवत्वलोहलेख्यत्वस्थलेपि मया केवलम् एकमेव मृदेव स्वीक्रियते, यत्र यत्र पार्थिवत्वं मृदि तत्र लोहलेख्यत्वम्। एतादृशं ज्ञानं बहुवारं जातं चेत् किं पार्थिवत्वलोहलेख्यत्वयोः मध्ये मया व्याप्तिरस्ति इति वक्तुं शक्यते वा। एवमेव धूमवान् वह्नेरित्यत्रापि यत्र यत्र वह्निः तत्र धूमः इति मया महानसे एव दृश्यते। तर्हि केवलं तत्रैव महानसे एव बहुवारं तथा दृष्टं चेत् किं वह्निः धूमव्याप्यः भवति वा, नैव भवति। अतः भूयसां दर्शनानां समाहारः एव भूयो दर्शनं, तस्मात् व्याप्तिनिश्चयः इति वक्तुं नैव शक्यते। तदेव उच्यते नाद्यः एकत्रैव सहचार दर्शन धारया व्याप्तिनिश्चय प्रसंगात्, व्याप्तिनिश्चय प्रसंगात् एकत्रैव नाम एकस्मिन्नेव अधिकरणे बहुवारं ज्ञानं जातं चेत् ततः निश्चयः व्याप्तिनिश्चयः भवति इति वक्तुं नैव शक्यते। न द्वितीय तृतीय नाम भूयसां साध्यहेतूनां दर्शनमिति वा, भूयस्सु अधिकरणेषु साध्यहेतूनां दर्शनमिति वा नैव सम्भवति। किमर्थम् इति चेत् क्वचित् स्थलविशेषे कथं भवति इत्युक्तौ साध्यः हेतुश्च एकत्रैव विद्यते, नाम एतद्रूपवान् एतद्रसात् इति भवति। इदं फलम् एतद्रूपवान् एतद्रसात् इति क्वचित् स्थलं साध्यहेतुकस्थलमेव इदम्। अत्र कथमस्ति, एतद्रूपम् एतत्फले एव भवति, एतद्रसः एतत्फले एव भवति।
तर्हि अत्र नाना हेतवः इति न सन्ति। नाम धूमवा वह्निमान् धूमादिति चेत् तत्र धूमव्यक्तयः नाना, वह्निव्यक्तयः नाना। एवमेव धूमाधिकरणं वह्न्यधिकरणं च नाना। किन्तु एतद्रूपवान् एतद्रसादित्यत्र रूपम् एतद्रूपम् एतद्रसः एकव्यक्तिः। नाम तत्र व्यक्ति नाम व्यक्तिषु नानात्वं नास्ति। नाना एतद्रूपाणि नाना एतद्रसाः इति वक्तुं नैव शक्यते। एतद्रूपम् एतद्रसश्च एतस्मिन्नेव फले विद्यते, अन्यत्र नास्ति। तर्हि किं जातम्? अधिकरणस्यापि नाम साध्यहेतूनामपि ऐक्यं नाम एकव्यक्तिकत्वमेव अस्ति, साध्यहेत्वधिकरणस्यापि एकव्यक्तिकत्वमेव। तादृशमपि हेतुः इष्यते, तयोर्मध्येपि व्याप्तिरस्ति इत्येव वक्तव्यम्। एतद्रूपवान् एतद्रसादित्यस्मात् अनुमतिर्भवति इति अङ्गीक्रियते। तर्हि कथं वा एतादृशस्थलेषु तर्हि अत्र भूयसां साध्यहेतूनां दर्शनमित्युच्यते चेत् भूयस्सु अधिकरणेषु साध्यहेतूनां दर्शनमित्युच्यते चेदपि अत्र नैव सम्भवति, भूयस्त्वं नास्ति। साध्यहेतुषु साध्यहेतोः अथवा तदधिकरणे वा भूयस्त्वमेव न सम्भवति, न प्रसिद्ध्यति। तर्हि भूयो दर्शनमित्येव नैव सम्भवति। तर्हि तत्र व्याप्तिनिश्चयः न सम्भवति चेत् ततः अनुमतिरेव न स्यात्। तदेव उच्यते। न द्वितीय तृतीयौ एतद्रूपवान् एतद्रसादित्यादौ साध्यहेत्वोः अधिकरणे च नाम साध्यहेत्वधिकरणे च भूयस्त्व अभावेन भूयस्त्वं नैव सम्भवति, एकमात्र व्यक्तिकत्वात्। सा भूयस्त्व अभावेन व्याप्ति अनिश्चय प्रसंगात् इत्यपि बोध्यम्। अतः भूयो दर्शनं व्याप्ति ज्ञानं प्रति कारणमिति वक्तुं नैव शक्यते इति मार्गान्तरेणापि उच्यते। तर्हि किम् इति मणिकार सिद्धान्तम् अवलम्ब्याः भूयो दर्शनम् इत्यस्य इति केवलं परिचायकं। कस्य परिचायकं? मणिकार मतस्य परिचायकं। तर्हि मणिकाराणां मते नाम तत्त्वचिन्तामणिकाराणां मते नाम गङ्गेशोपाध्यायानां मतम् अनुसृत्य प्रकृते अभिप्रेतं। तर्हि किं तेषां मतम् इति चेत् तत्र व्यभिचारज्ञान सहकृत सहचारज्ञानमेव व्याप्तिग्राहकं भवति इति तेषां मतम्। व्यभिचारज्ञान विरहेति व्याप्तिग्राहकत्वादिति तदेव। व्याप्तिश्च हेतुसमानाधिकरण किमस्ति? व्यभिचारज्ञान विरहेति व्याप्तिग्राहकत्वादिति नाम व्यभिचारज्ञान विरह सहकृतस्य सहचारज्ञानस्य व्याप्तिग्राहकत्वादिति भवतु। व्याप्तिश्च किं रूपा व्याप्तिः? हेतु समानाधिकरण अत्यंताभाव प्रतियोगिता अनवच्छेदक साध्यतावच्छेदकावच्छिन्न साध्याधिकरण वृत्तिता विशिष्ट हेतुतावच्छेदक रूपैव। हम इदानीं पश्यन्तु, हेतु व्यापक साध्य सामानाधिकरण्यं वस्तुगत्या व्याप्तिः, किन्तु प्रकृते सामानाधिकरण्य पर्यन्तम् अनुक्त्वा तादृश सामानाधिकरण्य तावच्छेदकं यद्धेतु तावच्छेदकम् इति पर्यन्तं गतम्। पुनरेकवारं पश्यन्तु। व्याप्तिश्च हेतु समानाधिकरण नाम हेत्वधिकरण वृत्ति अत्यंताभाव प्रतियोगिता अनवच्छेदकं यत् साध्यतावच्छेदकं तदवच्छिन्न नाम साध्यतावच्छेदकावच्छिन्न साध्याधिकरण वृत्तित्वं साध्यसामानाधिकरण। तत्र साध्याधिकरण वृत्तिता विशिष्टं यत् हेतुतावच्छेदकम् इति वृत्तितावच्छेदकं यद् हेतुतावच्छेदकम् इति पर्यन्तं गतम्। नाम धूमत्व पर्यंत नाम धूम समानाधिकरणात्यंताभाव प्रतियोगितानवच्छेदक वह्नित्वावच्छिन्नाधिकरण निरूपित वृत्तितावच्छेदकं यद् धूमत्वम् इति तादृश धूमत्व पर्यन्तं व्याप्तिः इति अंगीकार्या इत्यभिप्रायः। एवं रूपेण किमर्थम् अंगीकारणीयम् इति चेत् हेतु विशिष्ट हेतुतावच्छेदक रूपैव। किमर्थं? सामानाधिकरण्यान्तस्य रासभादि साधारण्याद् यदि केवलं धूमव्यापक वह्नि सामानाधिकरण्यम् इत्युच्यते यत्र स्थलविशेषे रासभः अस्ति तत्र धूमवह्न्योः अधिकरणे रासभः अस्ति यत्र स्थलविशेषे तत्र किं भवति? धूमव्यापकः वह्निः वह्न्यधिकरणवृत्तित्वं यथा धूमे तद्वदेव रासभेपि। तर्हि किं जातं? धूमव्यापक वह्नि सामानाधिकरण्यं रासभे अस्ति इत्यतः रासभादपि तत्र वह्नेः अनुमितिः स्यात्। किं रासभे वह्निव्याप्तिः इष्यते इति चेत् नेष्यते।
धूमव्यापक वह्नि सामानाधिकरण्यं धूमे एव इष्यते। वह्निव्याप्तिः धूमे एव इष्यते, न तु रासभे। किन्तु एतादृश सामानाधिकरण्य पर्यन्तमेव व्याप्तिरुच्यते, तर्हि तच्च सामानाधिकरण्यं रासभे अस्ति इति रासभे अतिव्याप्तिः स्यात्। अतः तद्वारणार्थं किं क्रियते इत्युक्तौ सामानाधिकरण्यतावच्छेदकं वृत्तितावच्छेदकं पर्यन्तं गम्यते। सामानाधिकरण्य नाम वृत्तित्वान्तं भवति। तादृश वृत्तित्वं कुत्र धूमे चेत् धूमे एव वृत्तित्वं धूमत्वं च। अतः वृत्तित्व विशिष्टं धूमत्वं नाम वृत्तिता अवच्छेदकं धूमत्वम् इति एतावत् पर्यन्तं धूमत्व पर्यन्तं तत्र व्याप्तिः इति वक्तव्यम् इति उच्यते। धूमत्व इदानीम् आशंका भवति, तर्हि किं जातम् एतावत् पर्यन्तं व्याप्तिर्नाम धूमव्यापक वह्न्यधिकरण वृत्तितावच्छेदक धूमत्वं व्याप्तिः। सामानाधिकरण्यं न व्याप्तिः, किन्तु सामानाधिकरण्य विशिष्ट हेतुतावच्छेदक पर्यन्तं व्याप्तिः। तर्हि हेतुतावच्छेदक पर्यन्तं व्याप्तिश्च धूमत्वान्तं व्याप्तिः इति जातम्। धूमव्यापक वह्नि सामानाधिकरण्य विशिष्ट धूमत्वान्तं व्याप्तिः सञ्जाता। तर्हि व्याप्तिः धूमत्वरूपा। व्याप्यतावच्छेदकं किम्? व्याप्यं वह्निः चेत् व्याप्यतावच्छेदकमपि अस्माकं धूमत्वमेव। तर्हि व्याप्तेरेव व्याप्यतावच्छेदकत्वं कथं वा सम्भवति इति आशंका भवति। अतः उच्यते तत्र धूमत्वादेः स्वरूपतः व्याप्यतावच्छेदकत्वं नाम यदा व्याप्यतावच्छेदकत्वम् उच्यते धूमत्वस्य केन रूपेण इति चेत् धूमत्वस्य स्वरूपतः नाम तत्र पुनः अन्यधर्म पुरस्कारेण तस्य नहि व्याप्यतावच्छेदकत्वं स्वरूपतः व्याप्यतावच्छेदकत्वं धूमत्वेन तादृशधूमत्वत्वादिरूपेण। तादृशधूमत्वत्वं नाम धूमव्यापक वह्नि सामानाधिकरण्य विशिष्ट धूमत्वत्वेन रूपेण च व्याप्तित्वं। व्याप्तिः धूमत्वान्ता खलु। तर्हि व्याप्तित्वं केन रूपेण? धूमत्वे धूमत्वत्वेन रूपेण, तदपि तादृश सामानाधिकरण्य विशिष्ट धूमत्वत्वेन रूपेण व्याप्तित्वम्। अतः अवच्छेद्यावच्छेदकयोरैक्येऽपि नक्षतिः नाम व्याप्यता धूमत्वम् इत्यनयोः ऐक्येऽपि नक्षतिः। व्याप्तेः क्षम्यतां व्याप्तेः व्याप्यतावच्छेदकस्य अनयोः द्वयोरपि ऐक्येऽपि नक्षतिः इत्यभिप्रायः। इत्थञ्च साध्यतावच्छेदके तथाविध प्रतियोगितावच्छेदकत्व रूप व्यभिचार ग्रह अभावः विपरीत ग्रहाभाव विधया हेतुः साध्य सामानाधिकरण वृत्ति हेतुतावच्छेदकांश ग्रहेतु विशेषण ज्ञान विधया सामानाधिकरण्य ज्ञानम हेतुरिति रीत्या व्यभिचार ज्ञानाभाव सामानाधिकरण्य ज्ञानयोः व्याप्तिग्रह हेतुत्वं। तर्हि व्याप्तिग्रहे व्यभिचार ज्ञान विरहस्य सहचार ज्ञानस्य च कथं वा हेतुत्वं संभवति इति चेत् व्याप्तिर्नाम इदानीं किं? व्याप्तिः धूमत्वपर्यन्ता धूमत्वान्ता व्याप्तिरस्ति। तत्र सामानाधिकरण्यं किमस्ति? विशेषणमस्ति। यतः सामानाधिकरण्य विशिष्ट धूमत्वान्ता व्याप्तिरित्युक्ता। तर्हि विशिष्टज्ञाने विशेषणज्ञानं हेतुरित्या सामानाधिकरण्यज्ञानं तत्र विशेषणज्ञानविधया हेतुर्भवति। अनन्तरं व्यभिचारज्ञान विरहः कथं भवति इत्युक्तौ व्यभिचारज्ञानं यदस्ति तत् प्रतिबन्धकमस्ति, अतः तद् अभावः कारणम् इति प्रतिबन्धक अभाव विधया व्यभिचार ज्ञान विरहः व्याप्तिज्ञाने कारणं भवति। व्यभिचारश्च किं रूपा? हेतु समानाधिकरणात्यन्ताभाव प्रतियोगिता अवच्छेदकत्व रूपा व्यभिचारः एव उच्यते। इत्थञ्च साध्यतावच्छेदके तथाविध नाम हेतु समानाधिकरणात्यन्ताभाव प्रतियोगिता अवच्छेदकत्वं व्यभिचारः। साध्यतावच्छेदके हेतु समानाधिकरणात्यन्ताभाव प्रतियोगिता अनवच्छेदकत्वं व्यापकत्वम् इत्युच्यते। व्यापकतावच्छेदकत्वं वस्तुगत्या तद्रूपं व्यापकत्वम् इत्यपि वक्तुं शक्यते। प्रतियोगिता अवच्छेदकत्वरूपं तदेव व्यभिचारः। तत्र साध्यतावच्छेदके यदि हेतु समानाधिकरणात्यन्ताभाव प्रतियोगिता अवच्छेदकत्वं ज्ञातं तर्हि व्यभिचारः। तर्हि एतादृश व्यभिचारज्ञानं तद् अनवच्छेदकत्व घटितं नाम हेतु समानाधिकरणात्यन्ताभाव प्रतियोगिता अनवच्छेदकत्व घटित व्याप्तिज्ञानं प्रतिबध्नाति इति प्रतिबन्धक अभाव विधया व्यभिचारज्ञान विरहः कारणं भवति। सहचारग्रहस्तु सामानाधिकरण्य सहचारं नाम सहचारः नाम सामानाधिकरण्यं। सामानाधिकरण्यं तु सामानाधिकरण्य तादृश व्यापक सामानाधिकरण्य विशिष्ट हेतुतावच्छेदक रूप व्याप्तिग्रहे रूप व्याप्तौ इदं विशेषणमस्ति सामान्यं सामानाधिकरण्यम्। अतः
तद व्यभिचारग्रह अभावः विपरीतग्रहाभावविधया हेतुः साध्य समानाधिकरण वृत्ति हेतु तावच्छेदकांशग्रहेतु नाम साध्य समानाधिकरण वृत्ति हेतु तावच्छेदक पर्यन्तं व्याप्तिः तादृश तदंशग्रहेतु विशेषण ज्ञान विधया सामानाधिकरण्य ज्ञानं हेतुः भवति। तत्र विशिष्ट ज्ञानं प्रति विशेषण ज्ञानं कारणमिति रीत्या तत्र सामानाधिकरण्य ज्ञानं हेतुर्भवति इत्यतः व्यभिचार ज्ञान विरहस्य सहचार ज्ञानस्यापि व्याप्तिग्रहे हेतुत्वम् एवं रीत्या उपपादनीयम् इति उच्यते। सामानाधिकरण्य ज्ञानयोः व्याप्तिग्रह हेतुत्वमिति ध्येयं। वस्तुतस्तु हेतुव्यापक साध्य सामानाधिकरण्यमेव व्याप्तिः। वस्तुतः हेतुव्यापक साध्य सामानाधिकरण्यम् इत्येतावतैव व्याप्तिरिति वक्तुं शक्यते। सामानाधिकरण्य विशिष्ट हेतुतावच्छेदकपर्यन्तं नापेक्षते इत्युच्यते। तर्हि रासभे अस्ति खलु न च व्याप्तेः रासभादिसाधारण्येन प्रमात्मक रासभलिङ्गक परामर्शात् भ्रमात्मक वह्न्यनुमित्यापत्तिः इति चेत् तथा नास्ति भोः। प्रमात्मक परामर्शस्य भ्रमात्मक वह्न्यनुमित्यजनकत्व नियमसत्वेन इष्टापत्तेरयोगात् इति वाच्यम्। तर्हि तथा तत्र वक्तुं नैव शक्यते। प्रमात्मक परामर्शात् भ्रमात्मक अनुमितिः इति वक्तुं नैव शक्यते। तर्हि यद्धर्मावच्छिन्न व्यापकत्वं व्याप्ति घटकं तद्धर्म धर्मितावच्छेदकक व्याप्ति प्रकारक निश्चयस्यैव अनुमिति हेतुत्वोपगमेन अदोषात्। यद्धर्मावच्छिन्न व्यापकत्वं व्याप्ति घटकं यद्धर्मावच्छिन्न निरूपित व्यापकत्वं धूमत्वावच्छिन्न निरूपित व्यापकत्वं व्याप्ति घटकं चेत् तद्धर्म धर्मितावच्छेदकक व्याप्ति प्रकारक निश्चय तद्धर्मः एव धर्मितावच्छेदकं धूमत्व धर्मितावच्छेदकक नाम धूमः वह्निव्याप्यः इत्याकारक व्याप्ति निश्चयस्यैव पर्वतो वह्निमान् इत्यनुमितिं प्रति कारणत्वम् इत्येवं रूपेण अत्र कार्यकारणभावस्य परिवर्तनं क्रियते। तर्हि किं जातं धूमत्वावच्छिन्न व्यापकत्वं यदि व्याप्ति घटकं तर्हि धूमत्व धर्मितावच्छेदकक व्याप्ति प्रकारक निश्चयेनैव पर्वतो वह्निमान् इत्यनुमितिर्जायते इति निश्चयः। तर्हि किं जातं रासभे सामानाधिकरण्य सत्त्वेपि न हि रासभत्वावच्छिन्न निरूपित व्यापकत्वं व्याप्ति घटकं। किमर्थं रासभ निरूपित व्यापकत्वं संभवति वा रासभाधिकरण वृत्ति अत्यन्ताभाव प्रतियोगिता अवच्छेदकमेव वह्नित्वं भवति न तु प्रतियोगिता अनवच्छेदकम् इत्यतः तत्र वह्नौ अथवा वह्नित्वे तादृश प्रतियोगिता अनवच्छेदकत्वं किं निरूपितं संभवति धूमत्वावच्छिन्न निरूपितमेव संभवति न तु रासभत्वावच्छिन्न निरूपितम्। अतः धूमत्वावच्छिन्न निरूपित व्यापकत्वमेव व्याप्ति घटकमिति वक्तव्यम्। तर्हि धूमत्व धर्मितावच्छेदकक नाम धूमत्व विशेष्यतावच्छेदकक ज्ञानम् इत्यभिप्रायः। नाम धूमः वह्निव्याप्यः इति व्याप्तिज्ञानमेव तत्र पर्वतो वह्निमान् इत्यनुमितिं प्रति कारणमिति कार्यकारणभावस्वीकारेणैव रासभज्ञानात् अनुवह्न्यनुमित्यापत्तिः इति वारयितुं शक्यते। इत्यतः सामानाधिकरण्य विशिष्ट धूमत्वम् इत्येतावत्पर्यन्तं व्याप्तिग्रहणम् इति नापेक्षते इति उच्यते। यद्धर्मावच्छिन्न व्यापकत्वं नाम यद्धर्मावच्छिन्न व्यापकत्वं नाम यद्धर्मावच्छिन्न निरूपित व्यापकत्वम् इति अत्र किंचित् विवरणम् अपेक्षते तदानीं स्फुटं ज्ञायते। यद्धर्मावच्छिन्न व्यापकत्वं व्याप्ति घटकं तद्धर्म धर्मितावच्छेदकक व्याप्ति प्रकारक निश्चयस्यैव अनुमिति हेतुत्वोपगमेन अदोषात्। अत एव व्याप्ति शरीरे धूमत्वत्व अप्रवेशेन लाघवमिति दिक्। तर्हि अनेन किं भवति यदि धूमत्वान्तं व्याप्तिरिति चेत् तर्हि किमुक्तं धूमत्वत्वेन रूपेण व्याप्तित्वं स्वरूपतः धूमत्वस्य व्याप्यतावच्छेदकत्वम् इति पूर्वं कल्पितं किञ्चित् तस्य कल्पनापि नापेक्षते। धूमत्वान्तं यदि व्याप्तिश्चेत् धूमत्वत्वमपि व्याप्ते किं धूमत्वत्वस्यापि अङ्गीकारः तत्र कार्यः भवति। व्याप्तित्वं केन रूपेण धूमत्वत्वेन रूपेण इति वक्तव्यम्। इदानीं च तादृशक्लेशः एव नास्ति इति अस्मिन् पक्षे लाघवमस्ति। अतः पूर्वोक्तस्थले रासभये व्याप्तिः नाम रासभये तादृश सामानाधिकरण्यान्त व्याप्तिरस्ति इत्यतः रासभविषयकव्याप्तिज्ञानादपि पर्वतो वह्निमान् इति प्रमात्मकानुमित्यापत्तिः इत्यादिकं प्रकृते नास्ति इति उच्यते। भवतु तर्हि अत्रैव स्थापयामः। अग्रे व्याख्यानम् एव अग्रिमपाठे पठामः।